न कश्चित् कस्यचित् मित्रं न कश्चित् कस्यचित् रिपुः व्यवहारेण एव जायन्ते मित्राणि रिपवस्तथा। अतः व्यवहारमेव सर्वम्। सर्वेभ्यः श्रोतृभ्यः नमो नमः। साप्ताहिकी इत्येतस्मिन् कार्यक्रमे भवतां समेषां स्वागतम्। अहमस्मि कार्यक्रमस्योद्घोषिका ऋचा झा। आगच्छन्तु अस्य साप्ताहिकी कार्यक्रमस्य प्रारम्भं कुर्मः। सर्वप्रथमं शृण्मः अस्य कार्यक्रमस्य प्राणभूतम् अद्यतनं सुभाषित, यत् प्रस्तौति अस्माकं सहयोगी पुरुषोत्तम शर्मा। सुखस्यानन्तरं दुःखं, दुःखस्यानन्तरं सुखं, न नित्यं लभते दुःखं, न नित्यं लभते सुखम। अर्थात सुख के पश्चात दुख और दुख के पश्चात सुख आता है। कोई भी न तो सदा दुख पाता है और न निरंतर सुख ही प्राप्त करता है। धन्यवाद। समीचीनम्। अधुना क्रमो वर्तते अग्रिमस्य प्रसङ्गप्रभागस्य, यत्र अद्य निधिः झा प्रस्तौति महाकवि कालिदास विरचितस्य अभिज्ञानशाकुन्तलस्य कानिचन श्लोकानि। यास्यति अद्य शकुन्तलेति हृदयम्, संस्पृष्टमुत्कण्ठया, कण्ठः स्तम्भितबाष्पवृत्तिकलुषः, चिन्ताजडं दर्शनम्, वैक्लव्यं मम तावदीदृशमिदम्, स्नेहादरण्यौकसः, पीड्यन्ते गृहिणः कथं नूतनया, विश्लेषदुःखैर्न वै, पातुं न प्रथमं व्यवस्यति जलम्, युष्माश्वपीतेषु या, नादत्ते प्रियमण्डनापि भवताम्, स्नेहेन या पल्लवम्, आद्येवः कुसुमप्रसूतिसमये, यस्या भवत्युत्सवः, सेयं याति शकुन्तला पतिगृहम्, सर्वैरनुज्ञायताम्। अहो अति मधुरा वाणी। श्रोतृवृन्दाः, सम्प्रति सप्ताहस्य प्रमुखाः वार्ताः आदाय उपस्थितास्ति मुदिता वेतालः। आगच्छन्तु जानीमः साप्ताहिकी वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी पञ्चराष्ट्राणाम् 8 दिवसीय यात्रारतौ विद्यते। यात्रावधौ प्रधानमन्त्री अस्य मासस्य 2 दिनात् 10 दिनाङ्कं यावत् घना, त्रिनिदाद एण्ड टोबैगो, अर्जेंटीना, ब्राजील, नामीबिया चेति राष्ट्राणां यात्रां विधास्यति। संसदः मानसून अर्थात् प्रावृट्ट सत्रम् अस्य मासस्य 21 दिनात् अगस्त 21 यावत् आयोजयिष्यते। एषमः प्रावृट्ट सत्रम् 22 दिवसात्मकं भविष्यति इति संसदीय कार्य मन्त्रालयेन आधिकारिक अधिसूचनायां पुष्टिः कृता। प्रसार भारत्याः अध्यक्षः नवनीत कुमार सहगलः गुरुवासरे नवदिल्ल्यां प्रसारणं, मीडिया प्रौद्योगिकीं च आधृत्य 29 अन्ताराष्ट्रियं सम्मेलनं, प्रदर्शनीं च उद्घाटितवान्। श्री सहगलेन उक्तं यत् विगतेषु 10 वर्षेषु डिजिटल आधारभूत संरचनायां प्रबल वृद्धिः सञ्जाता। प्रथमः खेलो इंडिया वाटर स्पोर्ट्स फेस्टिवल इति उत्सवः अगस्त मासस्य 21 दिनात् श्रीनगरस्य डल झील स्थले आयोजयिष्यते। खेलमन्त्रिणा मनसुख माण्डविया इत्यनेन अस्य घोषणा कृता। धन्यवादः। अयि अध्ययनशीलाः श्रोतारः,
साम्प्रतं प्रस्तूयते अस्माभिः विशिष्टः ज्ञानविज्ञानप्रभागः। एतस्मिन् अनुभागे वयं विशेषज्ञान् संस्कृतभाषया उत वा भारतीयपरम्परया सम्बद्धान् जनान् च आमन्त्रयामः। येषाम् अनुभवेभ्यः विचारेभ्यः च नवदृष्टिं प्रेरणां च प्राप्नुमः। अयं प्रभागः विशेषतया तेभ्यः श्रोतृभ्यः लाभप्रदः वर्तते ये संस्कृतभाषायां साहित्ये उत वा शास्त्रे गहनं गवेषणं कर्तुम् इच्छन्ति। अतः अद्य अस्माभिः सह उपस्थितो अस्ति अस्माकं सहयोगिना सुरेशचन्द्र शर्मणा सह महर्षि वाल्मीकि संस्कृत विश्वविद्यालयस्य ज्योतिष विभागस्य सहायकाचार्यः डॉक्टर नवीन शर्मा वर्यः। अयि संस्कृत सुरभारती समुपासकाः प्रियाः श्रोतृवर्याः, प्रभागेऽस्मिन् सर्वेषां श्रोतृवर्याणां हार्दिकम् अभिनन्दनं स्वागतं च। मित्राणि, आकाशवाण्याम् अस्माभिः सह संवादाय अद्य विराजन्ते हरियाणा प्रदेशस्थस्य महर्षि वाल्मीकि संस्कृत विश्वविद्यालयस्य ज्योतिषाचार्याः डॉक्टर नवीन शर्मा वर्याः। नवीन शर्मा महाभागानाम् आकाशवाणी पक्षतः हर्षातिरेक अभिनन्दन वचोभिः हार्दिकम् अभिनन्दनं स्वागतं च करोमि। अहं सुरेश चन्द्र शर्मा। सर्वेभ्यः नमो नमः। आकाशवाण्याः सर्वेषां कार्यकर्तॄणां हार्दिकम् अभिनन्दनम्। येषां सहयोगेन संस्कृत समाचाराः आकाशवाणी माध्यमेन प्रसार्यन्ते। कार्यक्रमेऽस्मिन् समुपस्थितानां डॉक्टर सुरेश शर्मणामपि अभिनन्दनं करोमि। शर्मा महोदयाः, संवाद प्रभागस्य प्रथमे अंशे प्रश्नः यत् कर्म विना जीवनस्य किमपि लक्ष्यं न सिद्ध्यति। वयं पश्यामः यत् कर्म जीवनस्य मूलम्, अतः किन्नाम कर्म इति ज्ञातुं जिज्ञासा। ज्योतिर्विज्ञाने कर्मणो गतिः प्राक्तन कर्म क्रियमाण कर्मेति द्विविधं भेदत्वेन जायते। प्राक्तन कर्मणोऽपि वयं विभागद्वयं कर्तुं शक्नुमः। संचित कर्म, प्रारब्ध कर्म चेति। एवं प्रकारेण ज्योतिषमर्मज्ञैः जन्मजन्मान्तरेषु अर्जितानां कर्मणां मुख्यरूपेण त्रयो भेदाः स्वीकृताः। क्रियमाण कर्म, संचित कर्म, प्रारब्ध कर्म च। प्रप्रथमं क्रियमाण कर्म। वर्तमानजीवने मानवः स्वेच्छानां पूर्त्यर्थं निरन्तररूपेण प्रयत्नशीलो भवति। वर्तमानजीवने वयं यानि कर्माणि कुर्मः तानि सर्वाणि क्रियमाण कर्माणि कथ्यन्ते। पुनश्च संचित कर्म। क्रियमाण कर्मभिः यः अनुभवः प्राप्यते सोऽनुभवः संस्काररूपेण मनसि विद्यमानो भवति, यः मृत्योरनन्तरं जीवेन सार्धं गच्छति। अनेन प्रकारेण अनेकेषु जन्मसु कृताः शुभाशुभकर्मणां संस्कारः मनसि संग्रहीताः जायन्ते, येन मनसः एव एको भागः निर्मीयते। संस्काराणाम् अयं संग्रहः संचित कर्मेति कथ्यते। पुनर्जन्मनि नवजीवनम् एतेभ्यः संचित कर्मेभ्यः अल्पांशभोगस्य कारणेन प्राप्यते। पुनश्च तृतीये प्रारब्ध कर्म। पूर्वजन्मनि अस्माभिः कृतसञ्चित कर्मणां यः कर्मफलांशः न भोक्तः तस्य भोगार्थं जीवेन प्राणिना वा नवीन शरीरधारणं क्रियते। यतो हि नवशरीरधारणं विना एतेषां भोगं न कर्तुं शक्यते। अयमेव फलांशः प्रारब्ध कर्मेति उच्यते। अनेन प्रकारेण क्रियमाण कर्मभिरेव संचित कर्म प्रारब्ध कर्म च निर्मीयेते। अतः मानवेन उभयकर्मणोः चिन्तां न कृत्वा क्रियमाण कर्मणः विषये एव चिन्तनीयम्। क्रियमाण कर्मेव सुष्ठुरूपेण करणीयम्, यस्मात् वर्तमानं भविष्यं च सकारात्मकम् उन्नतिदायकं च भविष्यतीति। बहुशोभनम्। आचार्यवर्याः, कर्म कतिविधम् इत्यस्मिन् विषये अपि शास्त्रवचनम् उपस्थापयन्तु। कर्म सिद्धान्तानुसारं कर्म विना किमपि फलं नैव प्राप्यते। मानवेन कृतशुभाशुभकर्मणां फलानि
इह जन्मनि पुनर्जन्मनि वा अवश्यमेव भोग्यानि भवन्ति। गीतानुसारं शुभाशुभकर्मणः चयनस्य अधिकारः मानवस्य एव वर्तते। अतः कर्मानुसारमेव शुभाशुभानि फलानि अपि प्राप्यन्ते। ज्योतिर्विज्ञाने कर्मणो गतिः प्राक्तन कर्म क्रियमाण कर्मेति भेदत्वेन संजायते। अत्र प्राक्तन कर्मणो अपि भागद्वयं भवति। संचितकर्म प्रारब्धकर्म चेति। क्रियमाण कर्मभिरेव संचितकर्म प्रारब्धकर्म च निर्मीयते। अतः मानवेन क्रियमाण कर्मणां विषये एव चिन्तनीयम्। यतो हि क्रियमाण कर्मभिः यो अनुभवः प्राप्यते सोऽनुभवः संस्काररूपेण मनसि विद्यमानो भवति, यः मृत्योरनन्तरं जीवेन सार्धं गच्छति। एवं प्रकारेण अनेकेषु जन्मसु कृतानां शुभाशुभकर्मणां संस्काराः मनसि संगृहीताः जायन्ते। यैः मनसः एव एको भागः निर्मीयते। संस्काराणाम् अयं संग्रह संचितकर्मेति कथ्यते। पुनर्जन्मनि नवजीवनम् एतेभ्यः संचितकर्मेभ्यः अल्पांशभोगस्य कारणेन एव प्राप्यते। शर्मा महोदयाः कृपया कर्म सिद्धान्तस्य इतोपि गहन दृष्टिं स्पष्टीकुर्वन्तु। सुकर्मणा व्यक्तेः पूर्णं सन्तुलितः च विकासो भवति। गृहे परिवारे च सुखमय वातावरणस्य निर्माणं जायते, येन अस्माकं परिवारः देशः सुदृढः समृद्धश्च भवति। राष्ट्रस्य प्रगत्यर्थम् आर्थिकसम्पन्नतां प्राप्त्यर्थं च आवश्यकं भवति यत् सुकर्मणः नूतनावसराः उत्पादनीयाः, येन अस्माकम् अर्थव्यवस्थायाः समाजस्य च विकासो भवेत्। मानवजीवनस्य प्रत्येकस्मिन् क्षेत्रे कर्मणः महद्योगदानं वर्तते। कर्म विना धर्मार्थ काम मोक्ष पुरुषार्थ चतुष्टयमपि न सम्भवति। आचार्य महोदयाः कर्मणः वैशिष्ट्यं प्रतिपादयन् कर्म विषये इतोपि स्पष्टीक्रियताम् यत् मानवेन कथं कर्म करणीयम्। अस्माभिः सर्वदैव ध्यातव्यम् यत् भाग्यस्य अपेक्षया कर्मणः महत्त्वम् अधिकं वर्तते। कर्म तु मानवस्य हस्ते अस्ति, परन्तु भाग्यं कदा प्रस्फुटितं भविष्यति इति न जाने। अतः कदापि भाग्यस्य प्रतीक्षा न करणीया। सर्वदैव पूर्णमनोयोगेन कर्म करणीयम्। जीवनस्य उन्नतिः भाग्यस्य प्रतीक्षया न, अपितु कर्मणैव सम्भवति। वारं वारं कर्मणा साफल्यम् अवश्यमेव प्राप्यते। अतीव शीघ्रतायां कदापि किमपि कर्म न करणीयम्। यतो हि शास्त्रेषु उक्तमस्ति यत् सहसा विदधेत् न क्रियां विवेकः परमापदां पदम्। शास्त्रवचनं वर्तते यत् यः जनः मित्रैः आप्तपुरुषैः वा परामर्शं स्वीकृत्य स्वबुद्धया विचारं कृत्वा कर्म करोति स लक्ष्म्याः यशसः वा पात्रं भवति। कर्मणा तु स्वयमेव विधाता अपि आबद्धो भवति। मान्यवर्याः कर्म विषये भवद्भिः ख्यापितैः शास्त्रीयवचनैः वयम् आनन्दिताः। एतस्मै संवादाय भवद्भिः स्वीयः बहुमूल्यसमयः कल्पितः। तदर्थम् आकाशवाणी पक्षतः पौनः पुन्येन हार्दाः धन्यवादाः, सादरं प्रणामाः, नमो नमः। पुनरेकवारम् आकाशवाण्याः सर्वेषां कार्यकर्तॄणां प्रबन्धसमिते सदस्यानां विशेषतः डॉक्टर सुरेश शर्मणां हार्दिकं धन्यवादं करोमि यत् अस्मिन् परिचय कार्यक्रमे माम् आहूतवान्। नमो नमः। ज्ञानवर्धकः आसीत् अयं संवादः। अयि प्रियाः श्रोतारः, अधुना क्रमो वर्तते संस्कृत दिग्दर्शनस्य, यत्र साधना शर्मा संस्कृतस्य प्रवर्धनाय जगति अनुष्ठिताः संस्कृत भाषायाः तत्सम्बन्धितानां च वार्ताः प्रस्तौति। विश्व संस्कृत सम्मेलने विदुषीभिः प्रस्तुतं शास्त्रज्ञानं शास्त्रार्थं च प्रतियोगी शास्त्र दीपिका द्वारा बालनन्दिनी ऑनलाइन शिक्षाशास्त्रस्य
आयोजनं भवति। आकाशवाण्याः संस्कृतसमाचारप्रसारणं जून मासस्य 30तमे दिनाङ्के 150तमं वर्षं पूरितम्। संस्कृतसाप्ताहिकी प्रसारणस्य अपि जुलाई मासस्य 5मे दिनाङ्के 5 वर्षं पूर्णम्। अस्तु, चलामस्तावत् बालश्रोतृभ्यः समर्पिते अग्रिमे बालवल्लरी प्रभागे, यत्र अद्य अस्माकं सहयोगिनी सुषमा कुमारी प्रस्तौति एकां कथाम्। अहो बालाः, अद्य वयं पञ्चतन्त्रस्य एकस्याः कथायाः विषये जानीमः। कथायाः शीर्षको वर्तते बिलस्य वाणी न कदापि मे श्रुता। बालाः, कस्मिंश्चित् वने खरनखरः नाम सिंहः प्रतिवसति स्म। सः कदाचित् इतस्ततः परिभ्रमन् क्षुधार्तः न किञ्चिदपि आहारं प्राप्तवान्। ततः सूर्यास्तसमये एकां महतीं गुहां दृष्ट्वा सः अचिन्तयत्, नूनमेतस्यां गुहायां रात्रौ कोऽपि जीवः आगच्छति, अतः अत्रैव निगूढो भूत्वा तिष्ठामि। एतस्मिन् अन्तरे गुहायाः स्वामी दधिपुच्छः नामकः शृगालः तत्र समागच्छत्। स च यावत् पश्यति तावत् सिंहपद्पद्धती गुहायां प्रविष्टा दृश्यते, न च बहिरागता। शृगालः अचिन्तयत्, अहो विनष्टोऽस्मि, नूनमस्मिन् बिले सिंहः अस्ति इति तर्कयामि, तत् किं करवाणि? एवं विचिन्त्य दूरस्थः रवं कर्तुम् आरब्धः। भो बिल्, किं न स्मरसि यन्मया त्वया सह समयः कृतोऽस्ति, यत् यदाहं बाह्यतः प्रत्यागमिष्यामि तदा त्वं माम् आकारयिष्यसि। यदि त्वं न आह्वयसि तर्हि अहं द्वितीयं बिलं यास्यामि। अथ एतत् श्रुत्वा सिंहः अचिन्तयत्, नूनमेषा गुहा स्वामिनः सदा स्माहमानं करोति, परन्तु मद्भयात् न किञ्चिदपि वदति, अथवा साधु इदम् उच्यते। भयसन्त्रस्तमनसां हस्तपादादिकाः क्रियाः प्रवर्तन्ते, न वाणी च वेपतुश्चाधिको भवेत् इति। समीचीना एषा कथा। प्रियाः सौहृदयाः श्रोतारः, इदानीमग्रिमः प्रभागो अस्ति एकं भारतं श्रेष्ठं भारतमिति, यत्र अस्माकं सहयोगी दीपक सौलंकी श्रावयति संस्कृत, हिंदी, गुजराती, बांग्ला, नेपाली, तेलुगु भाषासु नानाविध वाक्यानि। इससे कोई फर्क नहीं पड़ता कि आप कितना धीमे चलते हैं, अगर आप रुकते नहीं हैं। हिंदी, यदि भवान नैरन्तर्येण गच्छति तर्हि भवान कियत् मंदम चलति इति महत्वपूर्णम नास्ति। संस्कृत, જો તમે રોકાતા નથી તો તમે કેટલા ધીમા જાઓ છો તેનાથી કોઈ ફરક પડતો નથી। ગુજરાતી, આપની કતોટા ધીર ગતિતે જાન તો તે કિછુ જાય આશે ના যদি આપની થામેન ના। બાંગ્લા, যদি તપાઈ રોકીનું ભયન ભને તપાઈ કતિ વિસ્તારે જાનો હુંસ ભને कुराले फरक पार देना। नेपाली, मीरु आपक पोते येंद नेम्मदिगा वेल्लिना परवालेदु। तेलुगु, संघर्ष ही जीवन का सार है, इसके बिना कोई सफलता नहीं मिलती। हिंदी, संघर्षः ही जीवनस्य सारः, अनेन विहाय जीवने साफल्यम न प्राप्स्यते। संस्कृत, संघर्ष ही जीवनનો સાર છે, તેના વિના સફળતા મળતી નથી। ગુજરાતી, সংগ্রাম জীবনের মূল কথা, সংগ্রাম ছাড়া कौन साफल्य नहीं। बांग्ला, संघर्ष जीवन को सार हो, संघर्ष बिना सफलता हुंदै न। नेपाली, పోరాటం జీవితానికి సారాంశం, అది లేకుండా విజయం లేదు। तेलुगु, अयि श्रोतृवृन्दाः, अधुना तु आगतो अस्ति समयः प्रस्थान वेलायाः, किन्तु अग्रिमे सप्ताहे अस्मिन्नेव काले एकम् अभिनवमङ्कमादाय पुनः उपस्थास्यामहे। किन्तु स्मर्यताम् यत् भवतां सहभागित्वं समर्थनमेव अस्मान् प्रेरयति, अतः भवन्तः सर्वे स्वीय जिज्ञासां प्रतिपुष्टि प्रक्रियां च अवश्यमेव प्रेषयन्तु। अस्माकम् ईमेल सङ्केतो वर्तते energysanskrit@gmail.com इति। नमो नमः।